श्री अभयाञ्जनेयमहामन्त्रम् अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिव ऋषिः विराट् हनुमान् हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिव ऋषिः विराट् हनुमान् हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिवऋषिः विराट्चन्दः हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिवऋषिः विराट् हनुमान् हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिव ऋषिः विराट् चन्दः हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिवऋषिः विराट्चन्दः हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिव ऋषिः विराट् हनुमान् हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिवऋषिः विराट् हनुमान् हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिवऋषिः विराट्चन्दः हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिव ऋषिः विराट् हनुमान् हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा अस्य श्री आञ्जनेयमहामन्त्रस्य सदाशिव ऋषिः विराट्चन्दः हनुमान्देवता ह्रीं बीजं ह्रीं शक्तिः ह्रूं कीलकं सर्वाभीष्टसिद्ध्यर्थे विनियोगः ह्रामिति षडङ्गन्यासं कुर्यात् ॐ ह्रां ह्रीं महाबलपराक्रमाय श्रीरामदूताय आं ह्रीं क्रों हरिमर्कटमर्यटाय स्वाहा जै श्रीराम् जय श्रीराम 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 జై శ్రీరామ్ జై శ్రీరామ్ ఈ శ్లోకాలను ప్రతిరోజు పదకొండు సార్లు జపిస్తూ ఉండడం వల్ల చాలా మంచి శుభ ఫలితాలు కలుగుతాయి ప్రతి మంగళవారం శనివారంలలో పూజించిన సకల విఘ్నములు దోషములు తొలగి సర్వకార్య సిద్ధి కలుగును థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి